कंसोऽथ नारदगिरा व्रजवासिनं त्वाम् आकर्ण्यदेर्णहृदयः स हि गान्धिनेयम् आहूय कार्मुकमखच्छलतो भवन्तम् आनेतुमेन महिनो दहिनाथ शायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार सोऽयं रथेन सुकृती भवतो निवासं गच्छन्मनोरथगणांस्त्वयि धार्यमाणान् आस्वादयन्मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गम् भूयः क्रमादभिविशन् भवदङ्घ्रिपोतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरमवापनपङ्कजाक्षा पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्ववेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन् सायं स गोपभवनानि भवच्चरित्रागीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावद्ददर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तं सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेशौ मन्दस्मितार्द्रवदनौ स युवां ददर्श दोराद्रथात् समवरोह्य नमन्तमेनं उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिराकुशलानुयोगी पाणिं प्रगृह्य सबलोधगृहं निनेथ नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्यवार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहत्तेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे दूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।